श्रीगोपालसहस्रनामस्तोत्रम् ध्यानम् कस्तूरीतिलकमललाटपटले वक्षस्थले कौसुभम् नासाग्रेवरमौक्तिकम् करतले वेणुः करे कङ्कणम् सर्वाङ्गे हरिचन्दनम् सुललितम् कण्ठे च मुक्तावली गोपस्त्री परिवेष्टितो विजयते गोपालचूडामणिः स्तोत्रम् ओम् क्लीम् देवः कामदेवः कामबीजशिरोमणिः श्रीगोपालो महीपालः सर्ववेदाङ्गपारकः धरणीपालको धन्यः पुण्डरीकः सनातनः गोपतिर्भूपतिः शास्ता प्रहर्ता विश्वतोमुखः आदिकर्ता महाकर्ता महाकालः प्रतापवान् जगज्जीवो जगद्धात्ता जगद्भर्ता जगद्वसुः मत्स्यो भीमः पुहु भर्ता हर्ता वाराह नारायणो हृषिकेशो गोविन्दो गरुडध्वजः गोकुलेन्द्रो महाचन्द्रः शर्वरी प्रियकारकः कमला मुख लोलाक्ष पुण्डरीकशु भावः दुर्वासाः कपिलो भौमः सिन्धु सारङ्गमः गोविन्दो गोपतिर्गोत्रः कालिन्द्री प्रेम पूर्वकः गोप स्वामी गोकुलेन्द्रो गोवर्धन वरप्रदः नन्दादि गोकुल दाता दारिद्र्यभञ्जनः सर्व मङ्गलदाता च सर्वकाम आदिकर्ता महीभर्ता सर्वसागर सिन्धुजः गजगामी गजोद्धारी कामी काम कलानिधिः कलङ्करहितश्चन्द्रो बिम्बास्यो बिम्ब सत्तमः मालाकारः कृपाकारः कोकिलासुरभूषणः रामो नीलाम्बरु देवो हले दुर्दमममर्दनः सहस्राक्ष पुरी भेत्ता महामारी विनाशनः शिवः शिव तमो भेत्ता बालाराति प्रपूजकः कुमारी वरदाई च वर्ण्योमी न केतनः नरो नारायणो धीरो राधापति रुदारधीः श्रीपतिः श्रीनिधिः श्रीमान् मापतिः प्रतिराजः कुलग्रामी धामी ब्रह्म सनातनः रेवती रमणो राम रामाय रामायणशरीरोऽयम् रामी रामः श्रेयः पतिः शर्वरः शर्वरी शर्वः सर्वत्र शुभदायकः राधा राधी तु राधि राधा चित्त प्रमोदकः राधातिसुखोपे तु राधामोहन तत्परः राधावशीकरो राधा हृदयाम्भोज षट्पदः राधा लिङ्गन सम्मोहो राधा नरतन कौतुकः राधा, राधा सञ्जात कौतु सम्प्रीति राधा काम फलप्रदः बृन्दापतिः कोशिनिधिः कोक शोक विनाशकः चन्द्रापतिश्चन्द्रपतिश्चण्ड रामो दाशरथी रामो भृगुवंश समुद्भवः आत्मा रामो जितक्रोधो मोहो मोहान्ध वृषभानुर्भवो भावः काश्यपिः करुणानिधिः ोला हलो हली हाली हेली हल धर प्रियः राधा मुखाब्ज मार्तण्डो भास्करो रविजो विधुः विधिर्विधाता वरुणो वारुणो वरुणी वारुण। प्रियः रोहिणी हृदयानन्दी वसुदेवात्मजो बलि नीलाम्बरो रौहिणेयो जरासन्ध वधो मलः नागो विरुदो वीरहा वरदो बलि गोपथो विजयी ष्टः सनातनः परशुराम वचोग्राहि वरग्राहि शृगालः दमघोषोपदेष्टा च रथग्राहि सुदर्शनः वीरपत्नीय शस्त्राता जराव्याधि विघातकः द्वारकावास तत्त्वग्रो हुताशन वरप्रदः यमुना वेग सङ्घारी नीलाम्बरधरः प्रभुः विभो धन्वी गणेशो गणनायकः लक्ष्मणो लक्ष्मणो लक्षो रक्षो वंश विनाशनः वामनो वामनी भूतो वमनो वमनारुहः यशोदानन्दनः कर्ता यमलार्जुन मुक्तिरः उलूखली महामानी दामबद्धा वैषमी भक्तानुकारी भगवान् केशवोचल धारकः केशिहा मधुहामोहि वृषासुर्विघातकः अघासुर्विनाशी च पूतना मोक्षदायकः कुब्जा विनोदी भगवान् कंस्य मृत्युर्महामखी अश्वमेधो वाजपेयो गोमेधो नरमेधमान् कन्दर्प कोटि लावण्यश्चन्द्र रविकोटि प्रतीकाशो वायुकोटि महाबलः ब्रह्मा ब्रह्माण्डकर्ता च कमला वाञ्छितप्रदः कमला कमलाक्षश्च कमला मुखलो च कमला भय पुरन्दरः सौभाग्याधि चित्तोऽयम् महामारी महोत्कटः तारकारिः सुरत्रातामारी च शोभकारकः विश्वामित्र प्रियोतान्तो रामो राजीव लोचनः लङ्काधिपकुलध्वंसी विभीषणवरप्रदः सीतानन्दकरो रामो वीरो बन्धनः खर दूषण सन्हारी साकेत पुर्वासनः चन्द्रावलीपतिः कूलः केशी कंस मधोमरः माधवो मधुहा माध्वी माध्वी को माधवो मधुः मुञ्जाटवी गाह मानो धेनुकारिर्धरात्मजः वंशी वट विहारी च गोवर्धन तथा तालवनोद्देशि वन क्रीडावर्त कथाकारी वृषभानुसुतापतिः राधाप्राणसमो राधा, राधा वदनाब्जलमधुव्रतः गोपरञ्जन दैवज्ञो लीला कमल पूजितः क्रीडा कमल सन्दोहो गोपिका प्रीतिरञ्जनः रञ्जको रञ्जनो रङ्गो रङ्गी रङ्ग कामः कामारि भक्तोऽयम् पुराण पुरुषः कविः नारदो देवलो भीमो बालो बालोपालमुखाम्बुजः अम्बुजो ब्रह्म साक्षी च योगी दत्तवरो मुनिः ऋषभः पर्वतो ग्रामो नन्दी पवन वल्लभः पद्मनाभ सुरज्येष्ठो ब्रह्मा हि भूषितः गणानाम् त्राणकर्ता च गणेशो ग्रहिरो ग्रही गणाश्रयो गणाध्यक्षः क्रोडीकृत जगत्त्रयः यादवेन्द्रो द्वारकेन्द्रो धुरी भ्रमरः कुन्तली कुन्ती सुतरक्षी महामखी यमुना वरदाता च काश्यपस्य वरप्रदः शङ्खचूटवधू तामो गोपीरक्षणतत्परः पाञ्चजन्य करो रामी त्रिरामी वनजोज्जयः फाल्गुनः फाल्गुनः सखो विराधवधकारकः रुक्मिणी प्राणनाथश्च सत्यभामाम् प्रियङ्करः कल्प वृक्षो महावृक्षो दान वृक्षो महाफलः अङ्कुशो भूसुरो भामो भामको भ्रामको हरिः सरलः शाश्वतो वीरो यदुवंशी शिवात्मकः प्रद्युम्नो बलकर्ता च प्रहर्ता दैत्यः प्रभुः महाघनो महावीरो वनमाला विभूषणः तुलसी दाम सोभाड्यो जाल संधर विनाशन शूरः सूर्यो मृकण्डश्च भास्करो विश्व पूजितः रविस्तमोहावह्निश्च वाडवो वडवानलः दैत्यदर्प विनाशी च गरुडो गरुडाग्रजः गोपीनाथो महीनाथो बृन्दानाथो वरुधकः प्रपञ्ची पञ्च रूपश्च लता गुल्मश्च भूपतिः गङ्गा च यमुना रूपो गोदावत्रवती तथा कावेरी नर्मदातापि गण्डकी राजसस्ताम सहसत्वी सर्वाङ्गी सर्वलोचनः सुधामयोमृतमयो योगिनी वल्लभः शिवः बुद्धो बुद्धिमताम् श्रेष्ठो विष्णुर्जिष्णुः शचीपति वंशी वंश लोको विलोको मोहनाशनः रव रावो रवो रावो बालो बाल बलाहकः शिवो रुद्रो नलो नीलो लाङ्गली पारदः पावनो हंसो हंसारूढो जगत्पतिः मोहिनी मोहनो मायी महामायो महामखी वृषो वृषाकपिः कालः काली दमनकारकः कुब्जा भाग्यप्रदो वेरो रजकक्षयकारकः कोमलो वारुणो राजा चलको जलधारकः रकः सर्वपापघ्नः परमेश्वरी पितामहः खड्गधारी कृपाकारी राधा सुन्दरः द्वादशारण्य सम्भोगी शेष नागफलालयः कामः श्यामः सुख शीतः श्रीपतिः श्रीनिधिः श्री कृतिः हरिर्हरु न रोनारु नरोत्तम इषु प्रियः गोपाली चित्त च कर्ता संसारतारकः आदिदेवो महादेवो गौरी कुरु साधुर्मधुर्विधुर्धाता भ्राता कूरपरायणः रोलम्बी च हयग्रीवो वानरारिर्वनाश्रयः वनम् वनी वनाध्यक्षो महा वन्द्यो महामुनिः स्यमन्तकमणिप्राज्ञो विज्ञो विघ्न विघातकः गोवर्धनो वर्धनीयो वर्धनी वर्धन प्रियः वर्धन्यो वर्धनो वर्धि वर्धिन्यः सुमुख प्रियः वर्धितो वृद्धको ब्रिद्ध वृद्धो वृन्दारकजनप्रियः गोपाल रमणी भर्ता साम्बकुष्ठ विनाशनः रुक्मिणी हरणः प्रेम प्रेमी चन्द्रावलीपतिः श्रीकर्ता विश्व च नरु नारायणो बली गणो गणपतिश्चैव दत्तात्रेयो महामुनिः व्यासो नारायणो दिव्यो भव्यो भावुक धारकः स्वह श्रेयसम् शिवम् भद्रम् भावुकम् भविकम् शुभम् शुभात्मकः शुभः शास्ता प्रशास्ता मेघनादः ब्रह्मण्य देवो दीनानामुद्धार कृष्णः कमलपत्राक्षः कृष्णः कमललोचनः कृष्णः कामि सदा कृष्णः समस्तप्रियकारकः प्रियकारकः नन्दो नन्दी महानन्दी मादी मादन कः किलि मिलि हिलि गिलि गोली गोलो गोलालयो गुली गोग्गुली मारकी शाखी वटः पिप्पलकः कृते म्लेक्षः काल हर्ता च यशोदायश एव च अच्युतः केशवो विष्णोः हरिः सत्यो जनार्दनः हंसो नारायणो लीलो नीलो भक्तिपरायणः जानकी वल्लभो रामो विरामो विघ्ननाशनः सहस्रांशुर्महाभानुर्वीर महाभानुर समुद्रोऽधि कूपारः पारावारः सरित्पतिः गोकुलानन्दकारी च प्रतिज्ञा परिपालकः सदा रामः कृपा रामो महारामो धनुर्धरः पर्व तः पर्वताकारो गयो गेयो द्विजप्रियः कम्बलाश्वतरो रामो रामायण प्रवर्तकः द्योर्दिवो दिवसो दिव्यो भव्यो भावि भयापहः पार्वती भाग्य सहितो भ्राता लक्ष्मी विलासवान् विलासी साहसी सर्वी गर्वी गर्वित लोचनः मुरारिर्लोक धर्मज्ञो जीवनो जीवनान्तकः यमो यमारिर्यमनो यामी याम विधायकः वंशुली पांसुली पांशुः पाण्डुरर्जुन वल्लभः ललिता चंद्रिका माली माली मालाम्बुजाश्रयः अम्बुजाक्षो महायक्षो दक्षश्चिन्ता मणिः प्रभुः मणिर्दिन्मणिश्चैव केदारो बदराश्रयः बदरीवन सम्प्रीतो व्यासः सत्यवती सुतः अमरारी निहन्ता च सुधा सिन्धुर्विधुदयः चन्द्रो रविः शिवः शूली चक्री चैव गदाधरः श्रीकर्ता श्रीपतिः श्रीतः श्रीदेवो देवकीसुतः श्रीपतिः पुण्डरीकाक्षः पद्मनाभो जगत्पतिः वासुदेवो प्रमेयात्मा केशवो गरुडध्वजः नारायणः परन्धाम देवदेवो महेश्वरः चक्रपाणिः कलापूर्णो वेदवेद्यो दयानिधिः भगवान् सर्वभूतेशो गोपालः सर्वपालकः अनन्तो निर्गुणोऽनन्तो निर्विकल्पो निरञ्जनः निराधारो निराकारो निराभासो निराश्रयः पुरुषः प्रणवातीतो मुकुन्दः परमेश्वरः षड्वाणिः सार्वभौमो वैकुण्ठो भक्तवत्सलः विष्णुतामोदरः कृष्णो माधवो मथुरापतिः देवकी गर्भ सम्भूतो यशोदावत् सलूहरिः शिवः सङ्कर्षणः शम्भुर्भूतनाथो दिवस्पतिः अव्ययः सर्वधर्मज्ञो निर्मलो निरुपद्रवः निर्वाणनायको नित्यो नीलजीमूत सन्निभः कलाक्षयश्च सर्वज्ञः कमलारूप तत्परः ऋषि केशः प्रीतवासो वसुदेव प्रियात्मजः नवनीता नवनीताशनः प्रभुः पुराणपुरुषः श्रेष्ठः शङ्खपाणिः सुविक्रमः अनिरुद्धश्चक्ररथः सारङ्गपाणिश्चतुर्भुजः गदाधरः सुरार्तिघ्नो गोविन्दो नन्दकायुधः वृन्दावनचरः शौर्यर्वेणुवाद्य विशारदः तृणावर्तान्तको भीमो साहसू बहु शकटासुर सङ्हारी बकासुर विनाशनः धेनुकासुर पूतनारिः नृकेसरी पितामहो गुरुः साक्षी प्रत्यगात्मा सदाशिवः अप्रवेयः प्रभुः प्राज्ञो प्रत्यर्कः स्वप्नवर्धनः धन्यो मान्यो भवो भावो धीरः शान्तु जगद्गुरुः दिव्यो दैवज्ञो देवता गुरुः क्षीराभिषयनो धाता लक्ष्मी वाल्लक्ष्मणाग्रजः चन्द्रशेखर पूजितः लोकसाक्षी जगच्चक्षुः पुण्यचारित्र कीर्तनः कोटिमन्मथ सौन्दर्यो जगन्मोहन विग्रहः मन्दस्मित ततमो गोपो गोपिका परिवेष्टितः ुल्लारविन्द नयनश्चाणो रान्ध्र निषूदनः इन्दे वरदलश्यामो बहिर्वरहावतंसकः मुरलीनिदाहलादो दिव्यमाल्याम्बराश्रयः सुकपोल युगः शुभ्रु युगलः सुललाटकः कम्बु ग्रीवो विशालाक्षोल्लक्ष्मी वांशुभ लक्ष्मणः पीनवक्षाश्चतुर्बाहुश्चतुर्मूर्तिस्त्रिविक्रमः कलङ्करहितः शुद्धो दुष्टशत्रुनिबर्हणः किरीटकुण्डलधरः कटकाङ्गद मण्डितः मुद्रिकाभरणोपेतः कटिसूत्र विराजितः मञ्जरीरञ्जितः परः सर्वाभरणभूषितः विन्यस्तपादयुगलू दिव्यमङ्गल विग्रहः गोपिका नयनानन्दः पूर्णचन्द्र निवारनः समस्तजगदानन्दः सुन्दरो लोकनन्दनः यमुनातीर राधामन्मथ वैभवः गोपनारी प्रियोदान्तो दान्तु शृङ्गारमूर्तिः श्रीधाम तारको मूल सृष्टिसंरक्षणोपायः क्रूरासुर विभञ्जनः हा। नरकासुर हारी च मुरारिर्वैरिमर्दनः हा। आदितेय प्रियो दैत्य भीकरश्येन्दुशेखरः जरासन्ध कंसारातिः सुविक्रमः पुण्यशोकः कीर्तनीयो यादवेन्द्रो जगन्नुतः रुक्मिणी रमणः सत्य भामाजाम्बवती प्रियः मित्रबिन्दानजीति लक्ष्मणा समुपासितः सुधाकर कुले जातो अनन्त प्रबल विक्रमः सर्व सौभाग्य सम्पन्नो द्वारिकायामुपस्थितः भद्रासूर्य लीलामानुष विग्रहः षोडशस्त्रेषु भोगमोक्षैकदायकः वेदान्तवेद्यः संवेद्यो वैद्य ब्रह्माण्डनायकः गोवर्धन धनुनाथः सर्वजीवदयापरः मूर्तिमान् सर्वभूतात्मा भूतात्मा परायणः सर्वज्ञः सर्वसुलभः सर्वशास्त्रविशारदः सर्वशास्त्र विशारदः षड्गुणैश्वर्य सम्पन्नः पूर्णकामोद्धुरन्धरः महानुभावः कैवल्यधायको लोकनायकः आदिमध्यान्तरहितः शुद्धशात्विकविग्रहः असमानः समस्तात्मा शरणागत वत्सलः उत्पत्ति स्थिति सङ्घार कारणम् सर्वकारणम् गम्भीरः सर्वभावज्ञः सच्चिदानन्द विग्रहः विश्वक्सेनः सत्यसन्धः सत्यवान् सत्यविक्रमः सत्यव्रतः सत्यसञ्ज्ञः सर्वधर्मपरायणः आपन्नार्ति प्रशमनो द्रौपदी कन्दर् जनकः प्राज्ञो जगन्नाटक वैभवः भक्तिवश्यो गुणातीतः सर्वैश्वर्य प्रदायकः दमघोष सुतद्वेषी बाणबाहु विखण्डनः भीष्म भक्ति प्रदो दिव्यः कौरवान्वयनाशनः कौन्तेय प्रियबन्धुश्च पार्थ स्यन सारथिः नारसिंहो महावीरः स्तम्भ महाबलः प्रह्लाद सत्यो देव पूज्यो भयङ्करः उपेन्द्र इन्द्रावरजो वामनू बलिबन्धनः स्वामी सर्वदेव नमस्कृतः शेष पर्यङ्कशयनु वैन अव्याहत बलैश्वर्य सम्पन्नः पूर्णमानसः योगेश्वरेश्वरः साक्षी क्षेत्रज्ञो ज्ञानदायकः योगि हृत् योगमाया समन्वितः नादबिन्दुदलातीतश्चतुर्वर्ग सुशुम्लामार्ग सञ्चारी देहस्यान्तरसंस्थितः देहेन्द्रियमनः प्राणसाक्षी चेतः प्रसादकः सूक्ष्मः सर्वगतो देही ज्ञानदर्पण तत्तत्रायात्मकोऽव्यक्तः कुण्डली समुपाश्रितः ब्रह्मण्यः सर्वधर्मज्ञः शान्तो दान्तो गत श्रीनिवासः सदानन्दो विश्वमूर्तिर्महाप्रभुः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् पात् समस्त भुवना धारः समस्त प्राण रक्षकः समस्त सर्व गोपिका प्राण नित्योत्सवो नित्य सौख्यो नित्य श्री मङ्गलः व्यूहार्चितो जगन्नाथः श्री वैकुण्ठ पुराधिपः पूर्णानन्द घनीभूतो गोपवेश धरोहरिः कलापकुश मश्यामः कोमलः शान्तिविग्रहः विग्रहः गोपाङ्गनावृतोऽनन्तो वृन्दावन समाश्रयः वेणुवाद श्रेष्ठो देवानाम् हितकारकः बालक्रीडा समासक्तो नवनीतस्य तस्करः गोपाल कामिनी ज्योतिः पराकाशः परावासः परिस्फुटः अष्टादशाक्षरो मन्त्रो व्यापको लोकपावनः पावनः सप्त कोटि महामन्त्र शेखरो देवशेखरः विज्ञान ज्ञान सन्धानस्तेजो राशिर्जगत्पतिः भक्त लोक प्रसन्नात्मा भक्त मन्दार विग्रहः भक्त दारिद्र्य दमनो भक्तानाम् प्रीतिदायकः भक्ताधीनमनः पूज्यो भक्तलोक सर्व भक्ता सर्वभक्ताघौघ निकिन्तनः अपार करुणा सिंधु। भगवान श्री सम्मोहन भगवान् भक्ततत्परः एते श्रीसम्मोहनतन्त्रे पार्वतीश्वरसंवादे भूपालसहस्रनामस्तोत्रम् सम्पूर्णम्